हरि ओम सर्वेभ्यः भागवतरसरसिकेभ्यः सुप्रभातम्। नमांसि भूयांसि सूतः भगवतः श्रीकृष्णस्य महिमा महिमानं प्रतिपादयन् किमाख्यातीति जन्म गुह्यं भगवतो येतत्प्रयतो नरः सायं प्रातर्गृणन् भक्त्या दुःखग्रामाद् विमोच्यते दुःखग्रामाद् विमोच्यते। सूत आह हे शौनकादयो विप्राः भगवतो जन्म गुह्यं वर्तते। अर्थात भगवतः श्री कृष्णस्य दिव्य जन्म नाम कथाः अतीव गोपनीयाः वर्तन्ते। यो नरः भक्त्या सायं प्रातः गृणन् एतत् प्रयतः सः दुःखग्रामाद् विमुच्यते। अर्थात् भक्तिपूर्वकम् एकाग्रचित्तेन वा यो मनुष्यः यो नरः भगवतः अवतारकथानां प्रातःकाले सायंकाले च पाठं करोति सः दुःखसमूहाद् विमुक्तो भवति। अर्थात् सर्वदुःखात् विमुच्यते इति कथनस्य भावोऽयं भगवतः लीलावताराणां पाठमात्रेण सर्वदुःखानि विनश्यन्ति इति भगवतः परमपुरुषस्य परमात्मनः श्रीकृष्णस्य चरित्रमहिमा व्याख्यातः सूतेन। नमो नमः धन्यवादाः।